गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः श्री ब्रह्म एकमेव उपाधिभेदेन तस्य रूपाणि नाना श्रीरामकृष्णः विद्यमानसच्चिदानन्दब्रह्म एकमेव शक्तिभेदेन उपाधिभेदेन तस्य नानारूपाणि भवन्ति अतः एव भक्तः हे भगवति सर्वमपि त्वमेव इति गायति यत्र यत्र सृष्टिस्थितिप्रलयकार्याणि भवन्ति तत्र सर्वत्र शक्त्याः व्यक्तता भवति जलं स्तब्धं स्थितं चेदपि जलमेव ಊರ್ಮಿಬುಧಯುತ ಚೇದಪಿ ಜಲಮೇವ ಸಚಿಂದದ್ಯಾಶಕ್ತಿ ಸಾ ಸೃಷ್ಟಿ ಸ್ಥಿತಿಲಯ ಕಾರ್ಯಾ ಕೋತಿ ತತ್ತಾರನುಗುಣ ತಿನ್ನ ಎಷ್ಟ ಕ್ಯಾಪ್ಟನ ಯ ಕಾರ್ಯ ನ ಕೋತಿ तदा अपि एषः क्याप्टनः एव पूजाकार्यकरणसमये अपि क्याप्टनः एव गवर्नरं मेलितुं यदा गच्छति तदा अपि क्याप्टनः एव केवलम् उपाधिना नामानि भिन्नानि क्याप्टनः आम् सत्यं श्रीरामकृष्णः कदाचित् केशवसेनम् अहम् एतदेव अवदम् केप्टनः केशवसेनः भ्रष्टाचारी स्वेच्छाचारी सः बाबुः हु, साधुः न श्रीरामकृष्णः शिष्टान् भक्तान् मया केशवसेनः न मेलनीयः इति क्याप्टनः तस्य विषये एवं वदन्नस्ति अस्ति महाशय किन्तु भवान् भवतः इच्छानुगुणं करोति मया किं कर्तुं शक्यते श्रीरामकृष्णः कोपेन धनार्थं गवर्नर् समीपे त्वं गच्छसि खलु अहं केशवसेनस्य समीपे न गच्छेयं वा केशवसेनः भगवच्चिन्तनं करोति भगवन्नामोच्चारणं करोति भगवानेव एतत् जीवजगत् सर्वमपि इति त्वमेव किल वदसि तर्हि केशवे अपि भगवान् अस्त्येव एवमुक्त्वा परमहंसः सहसा प्रकोष्ठात् ईशान्यवरण्डं गतवान् केप्टनादिभक्ताः तस्य प्रतिनिवर्तनस्य प्रतीक्षां कुर्वन्तः प्रकोष्ठे एव उपविष्टाः सन्ति मास्टरः श्रीरामकृष्णम् अनुगतवान् तस्मिन्नेव ईशान्यवरण्डे नरेन्द्रः हाजरेण सह वदन् उपविष्टवान् आसीत् ಎಗತ್ ಸ್ವಪ್ನವತ್ ಅನಿತ್ಯ ಪೂಜಾನೈವೇದ್ಯಾಕ ಮಾನಸಿ ವಿಭ್ರ ಸ್ವಸ್ವ್ಯಾನೇ ಜೀವನದ ಲಕ್ಷ್ಯ ಹಾಜರ ವದ್ದ ಸ್ಮ ಅಹಂ ಸಹ ಇುಕ್ರಮಾತ್ಮತಿ ಸ್ಮ सः एवं सर्वं वदति स्म चेदपि धनमानादीन् प्रति तस्य दृष्टिः आसीत् श्रीरामकृष्णः हसन् हाजरां नरेन्द्रं च कस्मिन् विषये वदन्तौ स्तः नरेन्द्रः हसन् आवाम् महद्विषयकं वदन्तौ एषः विषयः साधारणजनैः न अवगम्यते श्रीरामकृष्णः हसन् किन्तु शुद्धज्ञानं शुद्धभक्तिः च द्वे अपि समाने एव शुद्धज्ञानं यत्र नयति तत्रैव शुद्धभक्तिः अपि नयति भक्तिमार्गः अतीवसुलभमार्गः नरेन्द्रः गीतं गीतवान् अम्ब हे ब्रह्ममयी मामपि प्रेम् नावुन्मत्तं कुरु ज्ञानेन वा विचारेण वा किं प्रयोजनम् अम्ब तव प्रेमसुरापानं करोमि भक्तचित्तापहारिणि मां मज्जय तव प्रेमसागरे अस्मिन् जगति उन्मत्तानां तव गृहे केचन हसन्ति केचन रुदन्ति केचन नृ त्यन्ति आनन्दपूर्णाः प्रेमपूर्णाः यशुमसिः बुद्धमोष गौराङ्गाः निश्चेतनाः जाताः अम्ब तेषां सङ्गादहं कदा धन्यः भवेयम् स्वर्गे पगलानां मेला यथा गुरुः तथा शिष्यः त्वं हि प्रेम्णा उन्मादिनी हे मातः त्वं हि पगलानां शिरोमणिः अम्ब माममुं दरिद्रप्रेमदासं प्रेमधनिनं कुरु